श्रीवेङ्कटेश्वर तूणकम् वज्रशङ्ख बाणचापा चिह्निताङ्घ्रि पङ्कजम् नर्तितायुतारुणाग्र्य निस्सरत्प्रभाकुलम् वज्रपाणि मुख्यलेख वन्दितं परात्परम् सज्जनार्चितं वृषाद्रि सार्वभौममाश्रये पञ्चबाणमोहनं विरिञ्चि जन्मकारणम् काञ्चनाम्बरोज्ज्वलं सचञ्चलाम्बुदप्रभम् चञ्चरीकसञ्चयाभा चञ्चलालकावृतम् किञ्चिदुद्धत भ्रुवं च वञ्चकं हरिं भजे मङ्गलाधिदैवतं भुजङ्गमाङ्गशायिनम् सङ्गरारी भङ्गशौण्ड मङ्गदाधिकोज्ज्वलम् अङ्गसङ्गी देहि नाम भङ्गुरार्थदायिनम् तुङ्गशेषशैलभव्य शृङ्गसङ्गिनं भजे कम्बुकण्ठमम्बुजात डम्बराम्बकद्वयम् शम्बरारितातमेन मम्बुराशीतल्पगम् बम्भरार्भकालिभव्य लम्बमानमौलिकम् शङ्खकुन्ददन्तवन्तम् उत्तमं भजामहे पङ्कजासनार्चतम् शशाङ्कशोभिताननम् कङ्कणादिदिव्यभूषण अङ्कितं वरप्रदम् कुङ्कुमाङ्कितोरसम् सशङ्खचक्रनन्दकम् वेङ्कटेशमिन्दिरा पदाङ्कितं भजामहे इति श्रीवेङ्कटेश तूणकम्।